ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्राग्वहतीयप्रकरणम् अथवा ठगधिकारप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ अस्माभिः सूत्रं पठितं प्राग्वहतेष्ठक् इति। तत्र नाम ठक् इति यः प्रत्ययः एतेन सूत्रेण उत्सर्गतया सूच्यमानः वर्तते तस्य अधिकारः इतः आरभ्य चतुर्थाध्यायस्य चतुर्थपादस्य नाम यस्मिन् पादे इदमेव सूत्रं प्राग्वहतेष्ठक् वर्तते इदमपि अस्मिन् चतुर्थे पादे एव वर्तते खलु। अपि च प्रथमं सूत्रं नाम अस्य पादस्य एव षट्सप्ततितमात् सूत्रात् पूर्वं प्राग्वहतेष्ठक् इत्यस्य अधिकारः भवति इति। अयं द्वितीयः महोत्सर्गः नाम महान् उत्सर्गः नाम पञ्चमहोत्सर्गाः अस्माभिः यथा अत्र सामान्येन चर्च्यन्ते तद्धितेषु तेषु अयं द्वितीयः। इतः पूर्वम् अणः क्षेत्रं समाप्तं द्वितीयः अयम् उत्सर्गः ठक् इति भवति। मध्ये अस्य बहवः अपवादाः तत्र आगमिष्यन्ति, यान् वयं पठिष्यामः। तत्र तदाहेतिमाशशब्दादिभ्यः उपसङ्ख्यानम् इति तदनन्तरम् अस्माभिः वार्तिकं पठितं। नाम तदाहेति माशब्दादिभ्यः उपसङ्ख्यानं, माशशब्दादि इति न क्षन्तव्यः, तदाहेति माशब्दादिभ्यः उपसङ्ख्यानम् इति। तत्र नाम तत् इति आह इत्यस्मिन् अर्थे माशब्दं कार्षिः इत्यादिषु वाक्येषु तत्र वाक्यैकदेशभूतः यः सङ्घातः समुदायः माशब्दम् इति तयोः मिलितयोः या प्रकृतिः माशब्द इति तादृशाः केचन शब्दाः माशब्दादयः शब्दाः तेभ्यः शब्देभ्यः ठक् प्रत्ययः भवति। अतः तत्र उदाहरणम् अस्माभिः पठितं माशब्दं कार्षीः इति यः आह सः माशब्दिकः भवति इति। एवं किल। ततः परं तत्र अस्माभिः नैवाभ्यां पदान्ताभ्यां पूर्वोक्ताभ्याम् ऐच् इत्यनेन सूत्रेण यः ऐजागमः स्वागतादिषु शब्देषु प्राप्तः भवति तस्य निषेधविधायकं सूत्रं पठितं स्वागतादीनां च इति। तत्र स्वागतम् इत्याह सः स्वागतिकः भवति इति उदाहरणम् अस्माभिः पठितं। तत्र आदिवृद्धिरेव भवति ठकि परतः किति च इत्यनेन, न तु औ इत्यस्य आगमः, ऐज् रूपस्य औ इत्यस्य आगमस्तु न भवति। अन्यथा तत्र सौवागतिकः इति अनिष्टं रूपं भवति स्म। तन्मा भूत एतदर्थं तत्र एतेन ऐजागमस्य निषेधः उच्यते सूत्रेण। तत्रैव स्वाध्वरिकः इति रूपं साधितं स्वध्वरस्य अपत्यं पुमान् इत्यस्मिन् अर्थे। एवं किल। किञ्च स्वध्वरस्य अपत्यं पुमान् स्वाध्वरिकः नैव तथा न स्वध्वरम् इति आह सः स्वाध्वरिकः इति। स्वागतम् इत्याह सः स्वागतिकः। एवं रीत्या अत्र विग्रहः अस्माभिः दृष्टः। तदनन्तरम् अत्र अपत्यार्थे दृष्टं क्व स्वङ्गस्य अपत्यं स्वाङ्गिः, व्यङ्गस्य अपत्यं व्याङ्गिः, न तु व्यङ्ग्यस्य इति अपि अत्र अवधानं कर्तव्यं। व्यङ्गस्य अपत्यं व्याङ्गिः, व्यडस्य अपत्यं व्याडिः। अत्र एषु सर्वेषु अपि प्रयोगेषु स्वङ्ग इति शब्दे वा
अपि च व्यङ्ग इति शब्दे, व्यड इति शब्दे च इत्यत्र सर्वत्रापि तत्र नाम ऐजागमः प्राप्यमाणः आसीत्, परन्तु ऐजागमस्य निषेधः स्वागतादीनां च इत्यनेन सूत्रेण कृतः। सम्यक् स्वागतादिगणे च ये शब्दाः भवन्ति तेषामपि अस्माभिः पाठः कृतः। सम्यक्। ततः तत्र अपि च एतद् रूपद्वयं खलु पठितम् अस्माभिः। आम्, स्वाध्वरिकः स्वागतिकः इत्यत्र आहौ प्रभूतादिभ्यः इति वार्तिकम् अग्रे पठिष्यते। तेन वार्तिकेन ठक् प्रत्ययः भवति इत्यपि अस्माभिः गतपाठे यद्यपि पठितमेव, परन्तु स्मृतम् अधुना तावदेव। समीचीनम्। अस्तु, एतावान् विषयः पठितः। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्। व्यडस्येति न विद्यते डो यस्य सः अडः विगतः अडः व्यडः तस्य अपत्यं पुमान् व्याडिः। तत्रापि ऐजागमः प्राप्तः भवति नैवाभ्याम् इत्यनेन, परन्तु स्वागतादीनां च इत्यनेन निषिध्यते इत्यर्थः। सम्यक्। ततः अग्रे तत्र प्रयोगान्तरं वर्तते। तस्य किञ्चित् आरम्भः कृतः आसीत्। नाम उदाहरणं वर्तते। किं व्याख्यात्रा तु साक्षात् स्वापतेयम् इति साध्यमानं वर्तते, परन्तु मूले ततः अपि पूर्वम् एकम् उदाहरणमस्ति। किं व्यवहारेण चरति व्यावहारिकः इति साधितमासीत् वा इति स्मरामि अहं गतपाठे। व्यवहारेण चरति इत्यस्मिन् अर्थे व्यवहार इति तृतीयान्तात् चरति इति एकं सूत्रम् अग्रे पठिष्यते। तेन सूत्रेण ठक् इति प्रत्ययः भवति। सम्यक्। अतः तत्र ठकि सति तदेव ठकि इति परतः नैवाभ्याम् इत्यनेन ऐजागमः प्राप्यमाणः आसीत्, परन्तु तस्य निषेधः स्वागतादीनां च इत्यनेन क्रियते। अतः आदिवृद्धिरेव भवति किति च इत्यनेन। अतः व्यावहारिकः ठस्य इकादेशे सति व्यावहारिकः इति रूपं तत्र सिद्धं भवति इति। समीचीनम्। ततः अग्रे स्वपतौ साधु स्वापतेयम् इति अधुना पठनीयं वर्तते। एवञ्च प्रकरणस्यास्य अस्माकं क्रमे प्राग्वहतीयप्रकरणं नाम तद्धितेषु प्राग्वहतीयप्रकरणस्य अथवा तत्र किमिति वक्तव्यं चेत् ठगधिकारस्यास्य द्वितीयः पाठः इदानीम् अग्रिमः एषः अस्माभिः अत्र आरभ्यते। समीचीनम्। आम्, तर्हि प्रकृते स्वापतेयम् इति अस्य रूपस्य सिद्धिः कर्तव्या वर्तते। तत्र किं कथयति व्याख्याता पश्यन्तु। पथ्यतिथि वसति स्वपतेर्ढञ् एवं रीत्या सूत्रमस्ति। अग्रे पठिष्यते अस्माभिः। पुनः पठामि। पथ्यतिथि वसति स्वपतेर्ढञ् इति। तत्र उपरि मूले तत्र विग्रहः प्रदर्शितः। कः? पश्यन्तु। स्वपतौ साधु स्वापतेयम् इति। तर्हि स्वपतौ साधु इत्यस्मिन् अर्थे तत्र स्वपति इत्यस्मात् शब्दात् एवं किल ढञ् प्रत्ययः भवति सप्तम्यन्तात्। केन? एतेनैव यद्व्याख्यात्रा उक्तं। किं? पथ्यतिथिः वसति स्वपतेर्ढञ्। अग्रे इदं सूत्रम् आगमिष्यति, पठिष्यामः। एवं खलु कथयति। द्वारादित्वात् ऐच् प्राप्तः नाम द्वारादीनां च इत्यनेन सूत्रेण ऐजागमः प्राप्तः भवति। तस्मिन् गणे अयं शब्दः पठितः स्यात्। अतः
यथा ऐजविधायकम् एकमेव सूत्रं न खलु। अस्तु, प्राप्तः निषिध्यते, नाम एतेन सूत्रेण तस्य ऐजागमस्य निषेधः क्रियते इत्यर्थः। अतः आदिवृद्धिरेव भवति णञि परतः केन, तद्धिते शोचामादेः इत्यनेन। अतः स्व इत्यत्र वकारोत्तरवृत्तीयः अकारः तस्य दीर्घो भवति, स्वापति। ढ एय, ढस्य एयादेशानन्तरं वस्तुतः आदिवृद्धिः कर्तव्या। भत्वात् इलोपः यस्य चैत्यनेन, अतः स्वापत् एय, स्वापतेय, सु पूर्वरूपं स्वापतेयम् इति रूपं तत्र भवति सिद्धं। सम्यक्। ततः अग्रे वार्तिकम् अस्ति। किं वार्तिकम्? आहौ प्रभूतादिभ्यः इत्युच्यते। आहौ इति आहि इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपं भवति आहौ इति। आहि इति मूलतः तत्र भवति। आहौ प्रभूतादिभ्यः, प्रभूतः आदौ येषां ते, प्रभूतादयः तेभ्यः, प्रभूतादिभ्यः पञ्चमी विभक्तेः एकवचनम् अत्र भवति। एवं व्याख्याता पश्यन्तु, वार्तिकस्य अर्थावगमनाय किञ्चन उपयोगिविषयं कथयन् अस्ति। किं कथयति पश्यन्तु। आह इति पदैकदेशादिकारस्य, आह इति पदैकदेशात् इकारस्य उच्चारणार्थः निर्देशः। आह इति पदैकदेशात् इकारस्य उच्चारणार्थः निर्देशः। अर्थात् कोऽर्थः नाम, आह इति पदं वर्तते खलु, तस्य अन्ते यः अकारः अस्ति तस्य इकारत्वेन पाठं कृतवान् अस्ति उच्चारणसौकर्यार्थं। वस्तुतः आह इति क्रियापदमेव अत्र, क्रियापदमेव इदं, किम् आह, परन्तु उच्चारणसौकर्यदृष्ट्या तत्र पदैकदेशात् इकारस्य, नाम आह इति यद् एकं पदं वर्तते तस्य एकदेशः यः अकारः वर्तते तस्य इकारत्वेन पाठं कृतवान् अस्ति। आह इत्यस्य आहि इति कृत्वा पाठं कृतवान् अस्ति वार्तिककारः उच्चारणसौकर्यार्थम्। उच्चारणार्थः निर्देशः। वस्तुतः तत्र कः आह इत्येव तत्र वस्तुतः क्रियापदम् इत्येव अस्माभिः बुद्धौ स्थापनीयम्। एवं खलु। कथयति तत् इति पूर्ववार्तिकात् अनुवर्तते। किं? तदा हेति मा शब्दादिभ्युपसङ्ख्यानम् इत्यस्मात् सूत्रात् तत् इत्यनुवर्तते। ततः वार्तिकस्य अर्थः एवं भवति। आहौ प्रभूतादिभ्यः इत्यस्य कथं भवति चेत्, आह इत्यर्थे, आह नाम कथयति, वदति इति। आह इत्यर्थे द्वितीयान्तेभ्यः, तदाह इत्यर्थे, तद् तत्र द्वितीयान्तम् इति अस्माभिः पूर्वमपि पठितमासीत्। आह इत्यर्थे द्वितीयान्तेभ्यः प्रभूतादिभ्यः ठग्वाच्यः इत्यर्थः, नाम ठक् इति प्रत्ययः वक्तव्यः इत्यर्थः। एवं खलु। तत्र इति वार्तिकस्य अर्थः उदाहरणं द्रष्टव्यं। प्रभूतादिगणे एते शब्दाः केचन के तत्र उदाह्रियते। पार्याप्तिकः, कथयति, तस्य विग्रहं कथयति, पर्याप्तम् आह इत्यर्थः। वा न वा? ततः नैव ततः पूर्वं व्याख्यात्र तु द्वितीयम् उदाहरणं स्वीकृतं। मूले ततः अपि पूर्वमपि एकम् उदाहरणमस्ति। किं? प्राभूतिकः इति पश्यन्तु। प्रभूतम् इति आह सः पर्याप्तः
इति पर्याप्तम् अस्ति इति यः कथयति सः भवति प्राभूतिकः। तर्हि तत्र प्रभूति इत्यस्मात् शब्दात् ठक् प्रत्ययः आहु प्रभूतादिभ्यः इत्यनेन भवति। अतः आदिवृद्ध्यादिकं विधाय इकादेशः तु भवति एव। तकारोत्तरवर्तिनः अकारस्य लोपः भवति। प्राभूत् इक प्राभूतिक सुप्रत्ययः सस्य ऋत्विसर्गे सति प्राभूतिकः इति रूपं तत्र सिद्धं भवति। एवं किल। तदनन्तरमस्ति प्रयोगः कः अयं पार्याप्तिकः इति। तत्र तस्य व्याख्यानं करोति। पर्याप्तम् आह अथवा पर्याप्तम् इति आह यः सः। एवं खलु। अतः पार्याप्तिकः इति तत्र तदेव पर्याप्त इत्यस्मात् शब्दात् ठकि सति यथा प्राभूतिकः इति रूपं साधितं तद्वत् पर्याप्त इत्यस्मात् तत्र ठकि सति इकादेशे आदिवृद्धौ अलोपे सति पार्याप्त इक पार्याप्तिक सुप्रत्ययः सस्य ऋत्वे सर्गे सति पार्याप्तिकः इति रूपं सिद्धं भवति। ततः अग्रे उदाह्रियते एकं नैव अग्रे वार्तिकम् अस्ति आदौ। पृच्छतौ सुस्नातादिभ्यः इत्यस्ति वार्तिकं। तत्र पृच्छतौ इति सप्तम्यन्तं पदं वर्तते। सुस्नातादिभ्यः इति पञ्चम्यन्तं पदं वर्तते। सुस्नातः आदौ येषां ते सुस्नातादयः। प्रभूतादिगणे एतेव शब्दाः, नाम एतत् शब्दद्वयमेव मन्तव्यं। प्रभूत अपि च पर्याप्त। प्रयोगानुसारम् अन्येपि शब्दाः द्रष्टुं शक्यन्ते अत्र। समीचीनं। किमुक्तं? पृच्छतौ सुस्नातादिभ्यः। कोऽर्थः? नाम पृच्छतौ नाम तद् पृच्छति। तत्र पृच्छति इति क्रियापदस्य अनुकरणं विधाय अत्र पृच्छतौ इति सप्तम्यन्तं प्रयुक्तं वर्तते। वस्तुतः पृच्छति नाम पृच्छां करोति इत्यस्मिन् अर्थे द्वितीयासमर्थात् प्रातिपदिकात् सुस्नातादिगणे पठितेभ्यः शब्देभ्यः ठक् इति प्रत्ययः भवति इति वार्तिकस्य अर्थः। सम्यक्। व्याख्याता अपि कथयन्नेव अस्ति खलु पृच्छतौ इति। तत् कथयति तत् इति अनुवर्तते। कुतः? तदा हेतिमा शब्दादिभ्यो संख्यानम् इत्यस्मात् तत् इत्यस्य अनुवर्तनं भवति। अग्रे कथयति पृच्छतीत्यर्थे द्वितीयान्तेभ्यः सुस्नातादिभ्यः ठगवाच्याः इत्यर्थः इति वार्तिकस्य अर्थः व्याख्यात्रा उक्तः, अधुना अस्माभिः दृष्टः। एवं खलु। तर्हि तत्र उदाह्रियते। मूले पश्यन्तु। व्याख्याता तत्र कथयति सौखशायनिक इति। परन्तु ततः पूर्वम् अन्यदपि उदाहरणमस्ति खलु मूले। पश्यन्तु किं सुस्नातं पृच्छति। एवं खलु। नाम सम्यक्तया स्नानं कृतं वा न वा इति यः पृच्छति कं सुस्नातं सः प्रष्टा सौस्नातिकः भवति। कुतः? तत्र सुस्नात इत्यस्मात् शब्दात् ठक् प्रत्ययः भवति। ठकि सति आदिवृद्धिः ठक् ठस्य इकादेशः आदिवृद्धिः अलोपः सौस्नात् इक सौस्नातिक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति सौस्नातिकः इति रूपं तत्र भवति सिद्धम्। तदेव सुखशयनं पृच्छति इत्यर्थः। नाम सुखपूर्वकं व्याख्यातः कथयन् अस्ति सुखपूर्वकं शयनं कृतं वा न वा इति यः पृच्छति सः नैव। एतत्तु अग्रिमम् उदाहरणं। सम्यक्तया स्नातं वा न वा इति सुस्नातं यः पृच्छति सः सौस्नातिकः। अग्रिमम् उदाहरणम् अस्ति यस्य व्याख्यात्रा चर्चा कृता। सौखशायनिक इति। मूले पश्यन्तु।
सौखशायनिकः तस्य अर्थं कथयति सुखशयनं पृच्छति इत्यर्थः। नाम सुखपूर्वकं शयनं कृतं वा न वा भवता अथवा भवद्भिः इति यः पृच्छति सः सौखशायनिकः भवति इत्यर्थः। कथयति अग्रे मूले अनुशतिकादिः कोऽर्थः अनुशतिकादिरिति नाम सुखशयनशब्दे इत्यर्थः। नाम सुखशयन इत्यत्र नाम सुखशयनशब्दः अनुशतिकादिः वर्तते। नाम अनुशतिकादिगणे पठितः वर्तते। किमर्थमिदं स्मारयति इति चेत् तदग्रे कथयति किं ततश्च अनुशतिकादीनां च इति पूर्वोत्तरपदयोः आदिवृद्धिरिति भावः। पूर्वम् इदं सूत्रम् अस्माभिः पठितं वर्तते। अतः पूर्वोत्तरपदयोः नाम तत्र पूर्वं पदं सुख इति, उत्तरपदं शयन इति, तयोः उभयोः अपि वृद्धिः भवति ठकि परतः। इकादेशः उभयपदवृद्धिः अलोपः सौखशयन् इक सौख नैव सौखशायन् इक सौखशायनिक इति रूपं तत्र भवति सिद्धं। सौखशायनिकः सम्यक्। ततः अग्रे कथयति वार्तिकान्तरं वर्तते अग्रे किं गच्छतौ परदारादिभ्यः इति। गच्छतौ सप्तम्यन्तं भवति परदारादिभ्यः परदाराः आदौ येषां ते परदारादयः अथवा परदार इति शब्दः आदौ येषां ते परदारादयः तेभ्यः परदारादिभ्यः कथयति तत् इत्यनुवर्तते। नाम तदा हेतिमा शब्दादिभ्यः उपसङ्ख्यानम् इति वार्तिकात् तद् इत्यस्य अनुवर्तनं भवति। कथयति गच्छति इत्यर्थे परदारादिभ्यः द्वितीयान्तेभ्यः ठग् इत्यर्थः। नाम ठक् इति प्रत्ययो भवति इत्यर्थः। तत्र उदाह्रियते किं पारदारिक इति। मूले पश्यन्तु पारदारिकः कथयति परदारान् गच्छति इत्यर्थः। नाम दार इति शब्दः पुल्लिङ्गे नित्यबहुवचनान्तः दाराः नाम पत्नी इत्यर्थः। एकवचने विद्यमाना यै अपि दाराः इति बहुवचनत्वमेव प्रयुज्यते, बहुवचनमेव प्रयुज्यते। नित्यबहुवचनान्तः सः शब्दः। तर्हि परदारान् गच्छति नाम अन्येषां याः स्त्रियः वर्तन्ते ताभिः सह सम्बन्धं करोति, अधार्मिकं सम्बन्धं करोति, सः पारदारिकः इति भवति। सम्यक्। तर्हि परदार इति शब्दात् प्रकृते ठक् प्रत्ययः आदिवृद्धिः किति च इत्यनेन इकादेशः अलोपः पारदार् इक पारदारिक पारदारिका सुप्रत्ययः स्वस्य ऋत्वविसर्गे सति पारदारिकः इति सिद्ध्यति। सम्यक्। अग्रे गौरुतल्पिकः इति अग्रिमम् उदाहरणम् अस्ति, मूले दत्तमस्ति। गौरुतल्पिकः कथयति गुरुतल्पं गच्छति इत्यर्थः। नाम गुरोः तत्र गुरुतल्प इत्यस्य शब्दस्य अर्थं करोति व्याख्याता। गुरुतल्पो गुरुस्त्री इति। गुरुतल्पः वस्तु तल्पः नाम शय्या यत्र गुरुः शेते, परन्तु अत्र लक्षणया गुरोः या स्त्री भवति तस्य गुरोः या पत्नी भवति सा गुरुस्त्री भवति। अतः गुरुतल्पं गच्छति नाम गुरुपत्न्या सह गमनं करोति, व्यभिचारं करोति, अधर्मं करोति यः सः कः भवति गौरुतल्पिकः। तत्र गुरुतल्प इत्यस्मात् शब्दात् ठक् इकादेशः आदिवृद्धिः गौरुतल्प इका
पकारोत्तरवर्तिनः अकारस्य लोपः गौरुतल्प् इक गौरुतल्पिका सुप्रत्ययः सस्यरुत्तविसर्गे सति गौरुतल्पिकः इति रूपं सिद्धं भवति। सम्यक्। इति गच्छतौ परदारादिभ्यः इति वार्तिकस्थम् उदाहरणद्वयं। सम्यक्। एवमेव अन्येऽपि प्रयोगाः एवं विधः यदि दृश्यन्ते श्रूयन्ते वा ते प्रकृते येषु गणेषु अन्तर्भावयितुं शक्यन्ते। यतः वार्तिकस्थाः एते गणाः इति कृत्वा एतेषां यावन्ति उदाहरणानि भाष्यादिषु दृश्यन्ते तानि एव उदाहरणानि सद्यः एतेषु गणेषु वर्तन्ते इत्येव तत्र चिन्तनीयं तावदेव। ततः अग्रिमं सूत्रम् अस्माभिः पठनीयं, सुपरिचितं, वारं वारम् अस्माभिः चर्चितं। प्राग्दीव्यतोण् इति प्रथमः महोत्सर्गः यदा आरब्धः तत्र विशेषेण अस्य स्मरणं कृतं, परन्तु वस्तुतः अधुना आगत्य इदं सूत्रम् अस्माभिः वर्तते पठ्यमानं। सम्यक्। सूत्रं वर्तते तेन दीव्यति खनति जयति जितम् इति। सूत्रे बहूनि पदानि सन्ति। प्रथमं पदं तेन, तद् इति शब्दस्य तृतीयान्तं। दीव्यति इति क्रियापदं भवति। दिवुक्रीडा विजिगीषादिषु अर्थेषु यः धातुः तस्य धातोः इदं क्रियापदं भवति। सम्यक्। तेन दीव्यति। तदनन्तरं खनति, खनति इत्यपि क्रियापदमेव भवति। खनु अवदारणे इति धातोः। जयति, जिजये इति धातोः लट्लकारस्य प्रथमपुरुषस्य एकवचने जयति इति क्रियापदं भवति। दीव्यति, खनति, जयति इमानि सर्वाणि अपि क्रियापदानि एव सन्ति। जितं, जितमिति प्रथमा विभक्तेः एकवचनं नपुंसकलिङ्गे भवति। अत्र प्राग्वहतेष्ठक् इत्यस्मात् सूत्रात् ठक् अपि च नाम सः औत्सर्गिकः ठक् खलु, अतः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एतत् सर्वमपि अत्र अनुवर्तते। समीचीनम्। ततः किं कथयति व्याख्याता इति पश्यामः। तेन दीव्यति, तेन खनति, तेन जयति, तेन जितम् इति विग्रहेषु तृतीयान्तात् ठक् इत्यर्थः। यतः प्रथमं पदमत्र तृतीयान्तं खलु, अतः तादृशात् तृतीयान्तात् प्रकृते ठक् प्रत्ययो भवति इति सूत्रस्य अर्थः अत्र अस्माभिः बोध्यः। अर्थः ज्ञातः। इदं क्रमशः उदाहरणं पश्यामः। तेन दीव्यति इत्यस्मिन् अर्थे एकम् उदाहरणं, ततः तेन खनति, ततः तेन जयति, ततः तेन जितमित्यादिषु अर्थेषु क्रमशः उदाहरणानि प्रस्तूयमानानि वर्तन्ते ग्रन्थकारेण। किं कथयति? अक्षैर्दीव्यति आक्षिकः। एवं खलु। अक्षैर्दीव्यति नाम द्यूतक्रीडार्थम् उपयुज्यमानः माध्यमविशेषः अक्षय इति उच्यते खलु। अक्षैः दीव्यति आक्षिकः। तर्हि अक्षैर्दीव्यति इत्यस्मिन् अर्थे अक्षशब्दात् ठक् प्रत्ययः। अक्ष ठक् इकादेशः आदिवृद्धिः अलोपः आक्ष इक आक्षिक सुप्रत्ययः सस्यरुत्वे विसर्गे सति आक्षिकः इति रूपं सिद्ध्यति। सम्यक्। एवमेव येन केनापि दीव्यति तस्मिन् अर्थे अयम् औत्सर्गिकः ठक् भवितुम् अर्हति, यदि कोऽपि अपवादः नास्ति तर्हि। अस्तु। अग्रे अभ्रया खनति। दीव्यति अर्थात् क्रीडति इत्यर्थः। अन्येपि अर्थाः भवितुम् अर्हन्ति। धातोः दिवुधातोः बहवः अर्थाः सन्ति, ते द्रष्टव्याः भवतु। अग्रे अभ्रया खनति। अभ्रया वा अभ्र्या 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 अभ्रया इति न अभ्र्या इति अस्ति।
तत्र किञ्चिदिव पाठः अस्फुटः वर्तते। भवतां यदि सम्यक् तर्हि तत् अस्तु, अन्यथा अभ्र्या इति अभऋ ऋ तत्र अकाररहितः, यथा मति मत्या, अभ्रि अभ्र्या इति। तर्हि तत्र कथयति मूले नैव व्याख्याता अभ्रि इत्यस्य शब्दस्य अर्थं कथयति। किम्? अभ्रिः कुद्दालः। कृषिक्षेत्रे कृषकेण येन उपकरणविशेषेण खननं खलु क्रियते, मृत्खननं, तदुपकरणम् अभ्रिः इत्युच्यते। तस्य नामान्तरं कुद्दालः इत्यपि भवति। अस्माकम् अत्र प्रान्तीयभाषायां हिमाचलेषु कुदाळि इति वदन्ति। तर्हि पश्यन्तु कथं संस्कृतस्य साम्यं वर्तते कुद्दालः इत्यनेन। अस्तु, तत्र कथयति उदाहरति तत्र किम्? अभ्र्या खनति आभ्रिकः। तर्हि अभ्रिशब्दात् ठकि सति इकादेशः आदिवृद्धिः इकारलोपः आभ्रिक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति आभ्रिकः इति रूपं तत्र भवति सिद्धम्। एवं खलु अक्षैर्जयति, द्यूतक्रीडायाम् अक्षैर्जयति, जयं प्राप्नोति, सः कः? आक्षिकः इति। एवं खलु तत्र अक्ष इति शब्दात् तद् ठकि सति आक्षिकः इति रूपं सिद्धं भवति। यथा अक्षैर्दिव्यति आक्षिकः, तद्वेद अक्षैर्जयति आक्षिकः, अर्थभेदः तावदेव, आक्षिकः इति रूपं सिद्धं भवति। नाम यः अक्षैर्जयति सः आक्षिकः, यः अभ्र्या खनति सः आभ्रिकः, यः अक्षैर्दीव्यति सः आक्षिकः। एवं रीत्या अर्थः ज्ञातव्यः शब्दस्य। कथयति अग्रे उदाहरणं पश्यन्तु। अक्षैर्जितम् आक्षिकम्। अक्षैर्जितं यत्किमपि धनं वा अथवा अन्यत् किमपि तत् आक्षिकम् इत्युच्यते। प्रत्ययः समानः, अर्थः भिन्नः, तावदेव। कथयति देवदत्तेन जितमित्यत्र तु न ठक्। एवं किल? देवदत्तेन जितम् इत्यस्मिन् अर्थे दैवदत्तिकम् इदम् इति वक्तुं न शक्नुमः। कुतः? कारणतृतीयान्तादेव तद्विधेः इति। तेन दिव्यति खनजितम् इत्यत्र तेन इत्यत्र या तृतीया विहिता सा तृतीया करणतृतीया वर्तते। कुतः? व्याख्यानात्। कर्तरि अपि तृतीया खलु भवति। कर्तृकर्णयोस्तृतीया, अनुक्ते कर्तरि अपि खलु तृतीया भवति। अतः सः कर्ता न अत्र। अत्र कर्तृतृतीया न ग्राह्या, नाम कर्तृतृतीयान्तम् अत्र न ग्राह्यं प्रकृते तु। करणतृतीयान्तादेव ठक् ज्ञातव्यः। तर्हि पश्यन्तु सर्वेषु अपि उदाहरणेषु अक्षैर्दिव्यति इत्यत्र वा, अभ्र्या खनति इत्यत्र वा, अक्षैर्जयति इत्यत्र वा, अक्षैर्जितमित्यत्र वा, अक्षैः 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 अभ्र्या इत्यादि इति सर्वमपि इत्यत्र सर्वत्रापि या तृतीया विभक्तिः सा तृतीया विभक्तिः करणतृतीया वर्तते इति बोध्यम्। समीचीनम्। ततः एतावानेव विशेषः एतत् सूत्रगतः भवति। ततः अग्रिमं सूत्रम् इदानीम् अस्माभिः पठ्यते। तच्च भवति एवं संस्कृतम् इत्यस्ति। प्रकृतसूत्रे एकमेव पदं भवति, प्रथमाविभक्तिः एकवचनं च अत्र भवति। अत्र तेन दीव्यति खनति जयति जितम् इत्यस्मात् सूत्रात् तेन इत्यनुवर्तते। ततः औत्सर्गिकः ठक् तु अत्र स्वकीयम् अधिकारं वहति एव। अतः ठकः सम्बन्धः अपि अत्र वर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एते च अधिकाराः अत्र अनुवर्तन्ते। सम्यक्।
ततः सूत्रार्थः व्याख्याता कथयति पश्यन्तु। तेनेत्येव नाम तेन दीव्यधिघनजयितम् इत्यतः तेन इत्यपि अनुवर्तते इति कथयति। संस्कृतमित्यर्थे तृतीयान्तात् ठक् इत्यर्थः। नाम तेन संस्कृतम् इत्यस्मिन् अर्थे तृतीयान्तात् ठक् इति प्रत्ययो भवति। सम्यक्। उदाहरणं पश्यन्तु मूले। दध्ना संस्कृतं दाधिकं। तर्हि दधि इत्यस्मात् शब्दात् दध्ना संस्कृतम् इत्यस्मिन् अर्थे संस्कृतम् इत्यनेन सूत्रेण ठक् इति प्रत्ययो भवति। अतः दधि ठक् ठस्य इकादेशः दधि इक आदिवृद्धिः दाधि इक धकारोत्तरवर्जनः इकारस्य लोपः दाध इक दाधिक ततः सुप्रत्ययः अं पूर्वरूपैकादेशे सति दाधिकम् इति रूपं सिद्धं भवति। अपरं रूपं मारीचिकम् इति वर्तते। तत्र मरीचेन संस्कृतम् इति विग्रहः। मरीचः पदार्थविशेषः अथवा औषधविशेषः। धान्यं सर्वमपि औषधमयमेव खलु, अतः वक्तुं शक्नुयाम। अस्तु, तेन संस्कृतं मारीचिकम् इति भवति। मरीचशब्दात् ठकि सति अन्या प्रक्रिया पूर्ववत्। इकादेशः आदिवृद्धिः अलोपः मारीचिका सुप्रत्ययः अं पूर्वरूपादिकं विधाय मारीचिकम् इति रूपं भवति सिद्धम्। सम्यक्। मरीचिभिः संस्कृतम् इत्यर्थः स्पष्टम्। मरीचिभिः संस्कृतम् इति कथम्? तर्हि मरीचिभिः मरीचि इति तर्हि इकारान्तोऽपि शब्दः वर्तते इति ज्ञायते। मरीचिभिः संस्कृतम् इति यदि उच्यते, एतेन विग्रहेण एवं ज्ञायते। अस्तु, भवितुमर्हति, क्लेशो नास्ति इत्यर्थः। भवतु इति एतावान् विशेषः संस्कृतम् इति सूत्रगतः। अग्रिमं सूत्रम् अत्र वर्तते कुलत्थकोपधादण् इति। कुलत्थकोपधातु इति एकं पदं वर्तते। पञ्चमी विभक्तेः एकवचनान्तम् इदं पदं भवति। अण् अण् इति प्रथमान्तं, प्रथमा विभक्तेः एकवचनान्तं रूपं भवति। प्रकृते कुलुत्थश्च कोपधश्च कुलुत्थकोपधं समाहारद्वन्द्वः भवति। तस्मात् कुलुत्थकोपधात्। कोपधः कोपध इति शब्देपि समासः वर्तते। कः? ककारः उपधा यस्य, अथवा कः उपधा यस्य। कः नाम ककारः, क वर्णः, क उपधा यस्य सः कोपधः। कोपधश्च कुलुत्थश्च कुलुत्थश्च कोपधश्च कुलुत्थकोपधं। तस्मात् कुलुत्थकोपधात् आहत्य बहुव्रीहिगर्भसमाहारद्वन्द्वसमासः प्रकृते भवति। सम्यक्। तर्हि प्रकृते किं किम् अनुवर्तते इति चेत् संस्कृतम् इत्यस्य अनुवर्तनम् अस्त्येव, एवं खलु। अपि च तेन दीव्यधिघनजयितम् इत्यस्मात् तेन ठक् नाम औत्सर्गिकः अत्र अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा। इमानि च सूत्राणि अत्र अनुवर्तन्ते। सम्यक्। ततः सूत्रार्थं पश्यामः। व्याख्याता किं कथयति पश्यन्तु। संस्कृतम् इत्यर्थे तृतीयान्तादित्यर्थः। नाम तृतीयान्तात् कुलुत्थकोपधात्, नाम कुलुत्थ इति शब्दात् अपि च कोपधः कश्चन शब्दः तादृशात् तृतीयान्तात्। तेन संस्कृतम् इत्यस्मिन् अर्थे
अण इति प्रत्ययो भवति। नाम ठक् प्रकृतेः आमामां नाम ठकं प्रबाध्य अण भवति इत्यर्थः अवगन्तव्यः। अत एव मूले उक्तं किं ठकोपवादः नाम औत्सर्गिकः यः ठक् तस्यायमपवादः इत्यर्थः। सम्यक्। किं किम् उदाहरणं दत्तं मूले इति चेत् कुलत्थैः संस्कृतं कौलत्थं। कुलत्थः धान्यविशेषः तेन संस्कृतं तत् किं भवति कौलत्थम् इति भवति। यत्किमपि भक्ष्यम् अथवा यः कोऽपि पदार्थविशेषः वा। एवं किल अग्रिमम् उदाहरणमस्ति तैन्तिणीकम् इत्यस्ति। एवं खलु अम्लयुक्तः पदार्थविशेषः वृक्षे जायते। तत्र विग्रहः प्रदर्श्यते व्याख्यात्रा किं तिन्तिणीकेन संस्कृतं खलु कोपधायं शब्दः तिन्तिणीक इति। तर्हि तिन्तिणीक इति शब्दात् ठकि सति आदिवृद्धिः आदौ इकादेशः आदिवृद्धिः ककारोत्तरवर्जनः अकारस्य लोपः तैन्तिणीक् इक नैव अत्र तु अणप्रत्ययः अस्ति खलु तैन्तिणीक अण। ओहो तर्हि गत उदाहरणं किं कौलत्थं संस्कृतं तत्र ठकन तत्रापि अणेव खलु कुलत्थ अण अणि सति कौलत्थं ठक् तु न भवत्येव अत्र। आमां तर्हि तैन्तिणीक इति शब्दात् अणि सति आदिवृद्धौ अलोपे च सति तैन्तिणीक् तैन्तिणीका सु अम्पूर्वरूपादिकं च विधाय तैन्तिणीकम् इति रूपं भवति तत्र सिद्धं। सम्यक्। ततः अस्मिन् सूत्रे तु एतावानेव विशेषः अत्र अवगन्तव्यः। अग्रिमं सूत्रम् अत्र भवति तरति इति अग्रिमं सूत्रम्। क्रियापदात्मकम् एकमेव इदं सूत्रं भवति। तृप्लवनसन्तरणयोः इति धातोः प्रथमपुरुषस्य एकवचने लट्लकारे तरति इति क्रियापदं भवति। समीचीनम्। प्रकृते औत्सर्गिकः ठक् अनुवर्तते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एतत् सर्वमपि अनुवर्तते। तत्र तेन दीव्यति चैतिजितम् इत्यस्मात् सूत्रात् तेन इत्यपि अनुवर्तते। समीचीनम्। अतः सूत्रार्थः उच्यते व्याख्यात्रा किं कथयति तरतीत्यर्थे तृतीयान्ताट्ठगित्यर्थः। परन्तु तरति तेन तरति इत्यस्मिन् अर्थे इति वक्तव्यं। यतः तेन इत्यपि अनुवर्तते अतः तृतीयान्तादेव अत एव उक्तं खलु तृतीयान्तात् इति ठग् भवति इति। सम्यक् उदाह्रियते मूले पश्यन्तु उडुपेन तरति औडुपिकः इति। उडुपः नाम नौ विशेषः एवं खलु। तेन तरति उडुपेन तरति नाम लघ्वी नौः या भवति तस्याः कृते उच्यते उडुपः। अतः उडुपेन तरति इत्यस्मिन् अर्थे उडुप इत्यस्मात् तृतीयान्तात् तत्र ठक् प्रत्ययः उडुप ठक् इकादेशः आदिवृद्धिः औडुप इक भत्वात् पकारोत्तरवर्जनः अकारस्य लोपः औडुप् इक औडुपिक सुप्रत्ययः सस्य ऋत्वविसर्गे सति औडुपिकः इति रूपं तत्र भवति सिद्धं। सम्यक्। ततः अस्मिन् सूत्रे तावत् एतावानेव विशेषः वर्तते।
अग्रे अत्र सूत्रं वर्तते तत् किम् इति चेत् नौ द्व्यचष्ठन् नैव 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 ततः अपि पूर्वम् अत्र सूत्रं वर्तते गोपुच्छाठञ् इति प्रकृते एवं किल गोपुच्छाठञ् प्रकृते द्वे पदे स्तः गोपुच्छात् इति एकं पदं ठञ् इति द्वितीयं पदं भवति गोः पुच्छं गोपुच्छं पुच्छं नाम लाङ्गूलं तस्मात् गोपुच्छात् इति तत्र गोपुच्छात् इत्यत्र पञ्चमी विभक्तेः एकवचनं भवति गोः पुच्छम् इत्यत्र तु षष्ठी तत्पुरुषसमासो भवति सम्यक् ठञ् ठञ् इति प्रथमाविभक्तेः एकवचनं भवति ठकः एषः अपवादः कः ठञ् समीचीनं प्रकृते तरति इत्यनुवर्तते तेन दीव्यति खनुति जयति जितम् इत्यतः तेन इत्यनुवर्तते ततः औत्सर्गिकः ठक् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद् वा एतत् सर्वमपि अनुवर्तते व्याख्याता कथयति सूत्रार्थं किं कथयति पश्यन्तु तरतीत्यर्थे तृतीयान्तात् इति शेषः नाम तरति इत्यर्थे तृतीयान्तात् गोपुच्छ इत्यस्मात् शब्दात् ठञ् इति प्रत्ययो भवति इत्यर्थः तत्र मूले केवलम् उदाहरणं दत्तं किं गौपुच्छिकः तावदेव गौपुच्छिकः तर्हि गोपुच्छेन तरति भवन्ति खलु बालाः ग्रामे दृष्टाः स्युः यद्यपि ते तु महिष्याः पुच्छम् आदाय अपि सरसि तरन्ति कदाचित् तादृशाः गावः अपि स्युः ये स्नातुकामाः सरसि प्रविशन्ति तेषां पुच्छं गृहीत्वा ते बालाः अपि यदि तरन्ति तर्हि ते अपि गौपुच्छिकाः बालाः इति पुराणेषु तत्र भिन्नप्रसङ्गाः अपि वर्तन्ते तत्र वैतरणी नदी भवति स्वर्गलोकयात्रायां तत्र तस्याः पारं गन्तुं गोः पुच्छं गृहीतुं भवति ग्राह्यं भवति अतः गौः पुच्छेन पारं नयति सः तद् गृहीत्वा तरणं कुर्वन् अग्रे गच्छति इत्यादिकं सर्वं तत्र उच्यते परन्तु तत्सर्वं साक्षात् नापि द्रष्टुं शक्यं यदि तर्हि वयं लोकेपि अद्यत्वे तादृशं दर्शनं कर्तुं शक्नुमः ग्रामादिषु लभ्यते एव तादृशं स्थलम् अथवा तादृशः परिवेशः ग्रामेषु यद्यपि लुप्यमानः सद्यः तथापि ग्रामेषु ये पशुपालनं कुर्वन्ति सरसि तडागे वा तान् पशून् स्नापयन्ति वा तत्र एषः प्रयोगः कर्तुं शक्यः अथवा द्रष्टुं शक्यः अस्तु तर्हि गोपुच्छेन तर्हि गोपुच्छ तर्हि गोपुच्छ इति शब्दात् ठञ् इकादेशः आदिवृद्धिः अलोपः गौपुच्छ गौपुच्छिका सुप्रत्ययः सस्यरुत्तविसर्गे सति गौपुच्छिकः प्रश्नः जायते कुतः ठञ् ठकापि गौपुच्छिकः इति रूपं सिद्ध्यति खलु इति चेत् स्वरे विशेषः ठञ् अस्ति ङित् अतः नित्यादिर्नित्यम् इति प्रायः स्वरप्रकरणे ङितः आदाय या विशिष्टा स्वरविशेषव्यवस्था उक्ता वर्तते सः स्वरः अत्र अपेक्षितः स्यात् अतः ठञः विधानं कृतम् इति भावयामि विशेषस्तु स्वरप्रकरणे ज्ञातो भविष्यति
समीचीनम् इति अयं विशेषः गोपुच्छाठिङ् इत्यत्र। इदानीम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं वर्तते एवं कथं नौ द्व्यचष्ठन् इति। प्रकृतसूत्रस्य पदच्छेदः द्रष्टव्यः। तत्र सूत्रे नौ द्व्यचः इति एकं पदं वर्तते, पञ्चम्यन्तं पञ्चमी विभक्तेः एकवचनान्तं वर्तते। ततः ठन् इति द्वितीयं पदं वर्तते, एकवचनान्तं तत्पदं भवति। नौ द्व्यचः इत्यत्र तु पञ्चम्यन्तम् इत्युक्तं खलु, पञ्चमी विभक्तेः एकवचनं, तस्य विग्रहं पश्यामः आदौ। नौश्च द्व्यच च, तत्र द्व्यच इत्यत्रापि समासः वर्तते। द्वौ अचौ यस्मिन् सः द्व्यच, समीचीनं, बहुव्रीहिः भवति। नौश्च द्व्यच च, नौ द्व्यचौ, एवं किल? नैव, नौ द्व्यच, नौ च द्व्यच च, नौ द्व्यच। कुतः? समाहारः अत्र वर्तते, समाहारद्वन्द्वः अत्र वर्तते। तस्मात् नौ द्व्यचः, अत एव एकवचनं श्रूयमाणं वर्तते, यतः समाहारः अत्र आश्रितः वर्तते सूत्रकारेण। अर्थात् नौ इति शब्दात्, अपि च तादृशः शब्दः यस्मिन् द्वौ एव अचौ स्तः, अर्थात् द्वौ एव स्वरौ स्तः, तादृशाच्च शब्दात् ष्ठन् इति प्रत्ययो भवति इत्यर्थः। सम्यक्। तत्र व्याख्याता कथयति ठन् इति शेषः, नाम नौ द्व्यचः ठन्, तत्र सन्धिकारणवशात् ष्टुत्वादिना मध्ये षकारः श्रूयते, अतः नौ द्व्यचः इति एकं पदं, ठन् इति च अपरं पदम् इति पदच्छेदं कुर्वन् अस्ति तावदेव। कथयति ष्टुत्वकृतः सस्य षकारः, नाम नौ द्व्यचस् ठन् इत्यवस्थायां स्तोः ष्टुनाष्टुः इत्यनेन सूत्रेण, वस्तुतः सूत्रं तु ष्टुनाष्टुः, परन्तु तत्र स्तोः इत्यनुवर्तते, अतः तत्र सकारस्य षकारो भवति इत्यर्थः। सम्यक्। आम्, प्रकृते तदेव तरति इत्यनुवर्तते, तेन दिव्यधिखनति चेदितम् इत्यस्मात् तेन इत्यनुवर्तते। ठक्, आम्, औत्सर्गिकः ठक्, प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एतत् सर्वमपि अनुवर्तते। ठकः अयम् अपवादः ठन्। सूत्रार्थं कथयति व्याख्याता, पश्यन्तु। तरतीत्यर्थे नौ शब्दात् द्व्यचश्च, क्षन्तव्यः, आमां, सम्यक्, नौ शब्दात् द्व्यचश्च तृतीयान्तात् ठन् इत्यर्थः। नाम नौ इत्यस्मात् शब्दात् द्व्यचः, नाम द्व्यच यः कोऽपि शब्दः, तस्मादपि कीदृशात् इति चेत् तृतीयान्तात् इति कथयति। तस्मात् कः प्रत्ययः इति चेत् ठन् इति प्रत्ययः भवति इत्यर्थः। सम्यक् उदाह्रियते। किम्? नाविकः, तत्र व्याख्यात्र विग्रहः क्रियते, नावातरति। तर्हि नावातरति इति विग्रहे नौ इति तृतीयान्तात् ठन्, ठस्य इकादेशः, आदिवृद्धेः अत्र निमित्तं नास्ति इति कृत्वा आदिवृद्धिस्तु अत्र न भविष्यति। सम्यक्। अथ नौ इक, तदनन्तरम् एचोयवायावः इत्यनेन औ स्थाने आवादेशः, न आव् इक नाविक, सुप्रत्ययः सस्य ऋत्वविसर्गे सति नाविकः इति रूपं सिद्धम्। उत्तमम्। अपरं रूपं द्व्यचः उदाहरणं दत्तम् अग्रे, किं? घटिकः, घटेन तरति इत्यर्थः। घटशब्दात् घटेन तरति इत्यस्मिन् अर्थे ठन्, ठनि सति ठस्य इकादेशः, नकारस्तु इति संज्ञकः, इकादेशः टकारोत्तरवर्तिनः अकारस्य लोपः, अतः घटिक, घट् इक, घटिक, सुप्रत्ययः सस्य ऋत्वविसर्गे सति
घटिकः इति रूपं भवति सिद्धम्। एवं खलु। ततः इतोपि उदाहरणान्तरं तृतीयम् उदाहरणं प्रस्तौति। द्व्यचः द्वितीयं सूत्रस्य तृतीयं च उदाहरणं। बाहुभ्यां तरति बाहुका स्त्री। अपि च गत उदाहरणे अवधानं कृतं खलु। घटेनापि तरणं सम्भवति खलु। घटं परावृत्य जले किञ्चिदिव निमज्ज्य तस्मिन् वायुः एव सम्पूरितः यदा भवति तदा तस्य निमज्जनं पूर्णतया जलेन भवति। अतः तद् घटं गृहीत्वा यः तरति सः घटिकः। आम्, अग्रे किं बाहुका बाहुभ्यां तरति बाहुका स्त्री। मूले पश्यन्तु। एवं किल। बाहुभ्यामेव तरति या, सा बाहुका स्त्री भवति। तत् बाहु इति शब्दात् तृतीयान्तात् तृतीयाद्विवचनान्तात् ठक् प्रत्ययः, क्षन्तव्य ठन् इति प्रत्ययः। बाहु ठन्, ठनः ठ अवशिष्यते, तस्य कः तदेव कथ्यते। उकः परत्वात् ठस्य कः केन इसुसुक्तान्तात् कः इत्यनेन सूत्रेण क इति आदेशः भवति। अतः बाहुका, ततः टाप् बाहुका आबाहुका, सुप्रत्ययः हल्ङ्यादिना सोर्लोपे सति बाहुका। तदेव अग्रे कथयन्नस्ति अदन्तत्वात् टाप्। अदन्तत्वात् प्रभृते टाप् प्रत्ययो भवति इत्यर्थः। सम्यक्। इति अस्मिन् सूत्रे एतावान् विशेषः भवति। नौ द्विचष्ठन् इति। अग्रे सूत्रं वर्तते अत्र किं चरति। चरति इति गतिभक्षणयोः इति धातोः लट्लकारस्य प्रथमपुरुषस्य एकवचने भवति क्रियापदम्। तत्र चरति इत्युक्तमेव। ततः अग्रे आम्, प्रकृते किं किम् अनुवर्तते तद् द्रष्टव्यं खलु, सूत्रार्थः साधनीयः खलु इति चेत् आम्, तेन दीव्यति खनजेदिदम् इत्यस्मात् तेन प्राग्वहतेष्ठकिति इत्यस्य अधिकारः अस्त्येव। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तथिताः समर्थानां प्रथमाद्वा एतत् सर्वमपि अनुवर्तते। एवं खलु। मूले ग्रन्थकारेण सूत्रार्थः कृतः वर्तते। पश्यन्तु। तृतीयान्तात् गच्छति भक्षयति इत्यर्थयोः ठक् स्यात्। तृतीयान्तः कश्चन शब्दः, तस्मात् तेन गच्छति अथवा तेन भक्षयति इत्यर्थद्वये ठक् इति प्रत्ययः भवति औत्सर्गिकः। कथमेवम् अर्थद्वयं लब्धं गच्छति भक्षयति इति चेत् तदेव व्याख्याता कथयन्नस्ति अग्रे। चरगतिभक्षणयोः इति चरधातोः अर्थद्वये वृत्तेरिति भावः। नाम धातुः अर्थद्वये वृत्तिं भजते, नाम तस्य अर्थद्वये प्रवृत्तिः भवति। गत्यर्थकोऽपि भक्षणार्थकोऽपि सः। अतः एवम् अर्थः लभ्यते। सम्यक्। तत्र प्रथमम् उदाहरणं प्रस्तूयते किं हस्तिना चरति हास्तिकः। कथयति ठनि इके नस्तद्धिते इति टिलोपः इति। परन्तु एतेन तु ठन्न क्रियते, ठक् क्रियते। अतः अत्र परिष्कारः अपेक्षितः इति भाति। यदि भवतामपि एषः पाठः वर्तते तर्हि सम्यक् कुर्वन्तु। ठकि इति कुर्वन्तु। ठकि इके नाम ठकि परतः तस्य ठकारस्य इकादेशे सति का स्थितिः जाता। हस्तिन्, हस्ति इत्यत्र कः शब्दः, नकारान्तः खलु, हस्तिन् इति। एवं खलु, विग्रहः कृतः खलु मूले हस्तिना चरति इति। तर्हि हस्तिन् इति शब्दः वर्तते। तर्हि हस्तिन् ठक्। एवं खलु, इकादेशः हस्तिन् इक आदिवृद्धि हास्तिन् इक नस्तद्धिते इत्यनेन टिलोपः।
हस्तिन् इत्यत्र इन् यः भागः, हास्तिन् इत्यत्र इन् यः टि भागः तस्य लोपः। हास्त इक, हास्तिका सुप्रत्ययः सस्य ऋत्विसर्गे सति हास्तिकः, नाम हस्तिना गच्छति इत्यर्थः। एवं खलु। शाकटिकः अग्रिमम् उदाहरणमस्ति खलु, तत्रापि एवमेव। किं शकटेन गच्छति, शाकटिकः, ठकि सति शाकटिकः। इकादेशः आदिवृद्धिः अलोपः शाकटिक् सुप्रत्ययस्य ऋत्विसर्गे सति शाकटिकः इति रूपं सिद्धं भवति। भक्षणार्थे एकम् उदाहरणं ददाति। किं दध्ना भक्षयति इति दाधिकः। यः दध्ना भक्षयति सः दाधिकः। तर्हि दधिशब्दात् ठक् कित्वात्, ठक् ठस्य इकादेशः कित्वात् आदिवृद्धिः दाधि इक इकारलोपः दाध् इक दाधिक सुप्रत्ययस्य ऋत्विसर्गे सति दाधिकः इति रूपं सिद्धं भवति। इत्येवम् एतावान् विशेषः एतत् सूत्रगतः भवति। एवञ्च पाठस्य तावत् अत्रैव संहरणं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। एवञ्च अस्माकं क्रमे तद्धितेषु प्राग्वहतीयप्रकरणस्य अथवा ठगाधिकारप्रकरणस्यास्य एषः तत्र द्वितीयः पाठः सम्पन्नतां गतः।